तदा तं वसुदेवोऽपि नीतिज्ञप्रत्यभाषत। कंस सत्यं ब्रवीं यद्य सत्याधारं जगत्त्रयं दास्यामि देवकी पुत्रान् उत्पन्नांस्तव सर्वशः जातं सुतं तुभ्यं न दास्यामि यदि प्रभो। कुम्भीपाके तदा घोरे पतन्तु मम पूर्वजाः। श्रुत्वाथ वचनं सत्यं पौरवा ये पुरस्थिताः ऊचुस्ते त्वरिता कंसं साधु साधु पुनः पुनः। समिथ्याभाषते क्वापि वसुदेवो महामनाः। केशं मुञ्च महाभागस्त्रीहत्यापातकं तथा। व्यासोवाच एवं प्रबोधितः कंसो यदुवृद्धैर्महात्मभिः क्रोधं त्यक्त्वा स्थितस्तत्र सत्यवाक्यानुमोदितः। ततो दुन्दुभयो नेदुर्वादित्राणि च सस्वनुः। जयशब्दस्तु सर्वेषाम् उत्पन्नस्तत्र संसदि। प्रसाद्यकंसं प्रतिमोच्य देवकीं महायशाशूरसुतस्तदानीं जगामगेहं स्वजनानुनुवृतो नवोड्डया वीतभयस्तरस्वी। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां चतुर्थस्कन्धे कृष्णावतारकथोपक्रमवर्णनं नाम विंशोऽध्यायः। अथैकविंशोऽध्यायः। व्यासोवाच अथ काले तु सम्प्राप्ते देवकी देवरूपिणी गर्भं दधार विधिवत् वसुदेवेन संगता। पूर्णे दशमे मासे सुषुवे सुतमुत्तमं रूपावयवसंपन्नं देवकी प्रथमं यदा तदाह वसुदेवस्तां सत्यवाक्यानुमोदितः। भावित्वा च महाभागो देवकीं देवमातरं वरोरुसमयं मे त्वं जानासि स्वसुतार्पणे मोचिता त्वं महाभागे शपथेन मया तदा। इमं पुत्रं सुखे शान्ते दास्यामि भ्रातृसूणवे। विचित्रकर्मणां पाको दुर्ज्ञेयो ह्यकृतात्मभिः। सर्वेषां किल जीवानां कालपाषाणुवर्तिनां भोक्तव्यं स्वकृतं कर्म शुभं वा यदि वा शुभं। प्रारब्धं सर्वत्रैवात्र जीवस्य विधिनिर्मितं। देवक्युवाच स्वामिन् पूर्वं कृतं कर्म भोक्तव्यं सर्वथा नृभिः। तीर्थैस्तपोभिर्दानैर्वा किं न याति क्षयं हि तत् लिखितो धर्मशास्त्रेषु प्रायश्चित्तविधिर्नृप। पूर्वार्जितानां पापानां विनाशाय महात्मभिः ब्रह्मा हेमहारी च सुरापो गुरुतल्पगः द्वादशा
दव्रते चीर्णे शुद्धिं याति यतस्ततः मन्वादिभिर्यथोद्दिष्टं प्रायश्चित्तं विधानतः तथा कृत्वा नरपापान्मुच्यते वानवानघ विगीतवचनास्ते किं मुनयस्तत्त्वदर्शिनः याज्ञवल्क्यादयः सर्वे धर्मशास्त्रप्रवर्तकाः भवितव्यं भवत्येव यद्येवं विनश्चय प्रभो यद्येवं निश्चय प्रभो आयुर्वेदसमित्यैव मन्त्रवादास्तथा किलाः उद्यमस्तु व्रता सर्वं एवं चेद्यैव निर्मितम् भवितव्यं भवत्येव प्रवृत्तिस्तु निरर्थिका अग्निष्टोमादिकं व्यर्थं नियतं स्वर्गसाधनं यदा तदा प्रमाणं हि वृथैव परिभाषितं विथते तत्प्रमाणे तु धर्मोच्छेदकृतो कुतो न हि उद्यमे च कृते सिद्धिः प्रत्यक्षेनैव साध्यते तस्मादत्र प्रकर्तव्यः प्रपञ्चश्चित्तकल्पितः यथायं बालकक्षेमं प्राप्नोति मम पुत्रकः नित्या यदि प्रकर्तव्यं वचनं शुभमिच्छता न तत्र दूषणं किञ्चित् प्रवदन्ति मणीषिणः वसुदेव उवाच निशामय महाभागे सत्यमेतद्ब्रवीमि ते उद्यमः खलु कर्तव्यः फलं दैववशानुगम् त्रिविधानीह कर्माणि संसारेत्र पुराविदः।